श्रीपशुपति अष्टकम् ध्याये नित्यं महिषं रजतगिरिनिभं गिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तु वसानम् विस्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं पशुपतिं द्युपतिं धरणीपतिं भुजगलोकपतिं च सतीपतिं प्रणतभक्तजनार्तिहरं परं भजतरे रे मनुजा गिरिजापतिं न जनको जननी न च सोदरो न तनयो न च भूरिबलं कुलम् अवतिकोऽपि न कालवशं गतं भजतरे रे मनुजागिरिजापतिं मुरजण्डिं दिमवाद्यविलक्षणं मधुरपञ्चमनादविनाशव्रदम् सेवितं भजतरे रे शरणदं सुखदं शरणान्वितं शिव शिवेति शिवेति नृणाम् अभयदं करुणावरुणालयम् भजतरे रे मनुजागिरिजापतिं नरशिरोरचितं मणिकुण्डलं भुजगहारमुदं वृषभध्वजं चितिरजोधवलीकृतविग्रहम् भजतरे मनुजा मनुजागिरिजापतिं मकविनाशकरं शशिशेखरम् सततमध्वरभाजिफलप्रदम् प्रलय दग्धसुरासुरमानवम् भजत रे मदमपास्य चिरं हृदि संस्थितम् मरणजन्मजराभयपीडितम् जगदुदीक्ष समीपभयाकुलम् भजत रे मनुजागिरिजापतिम् हरिविरं शिशुराधिपपूजितम् यमजने स धनेश नमस्कृतम् त्रिनयनम् भुवनत्रितयाधिपम् भजत रे मनुजागिरिजापतिम् पशुपतेरिदमष्टकमद्भुतं विरचितं पृथिवीपतिसूरिणा पठति संसृणुते मनुजः सदा शिवपुरीं वसते लभते मुदम् इति श्रीपृथिवीपतिसूरिविरचितं श्रीपशुपत्यष्टकं सम्पूर्णम्